अभिवादये अहमस्मि सत्यप्रिया तत्र भवतां भवतीनां च स्वागतं दूरदर्शन वार्ता प्रसारणे अस्मिन् अथ वार्ताः। प्रधानमंत्री नरेन्द्र मोदी प्राभाषत यत् वृत्तितायाः प्रवर्धितः उद्योगः संदेहमूलकोऽस्ति परञ्च विशिष्टोपलब्धिप्राप्तये पन्थाः विश्वासात् प्रशस्तो भवति। नवदिल्ल्याम् एकस्मिन् समारोहे रेड टेप टू रेड कार्पेट एंड देन सम नामक पुस्तकस्य लोकार्पणावसरे प्रधानमन्त्रिणा भारते नियामक वातावरणं सरलीकर्तुं केन्द्र प्रशासन पक्षतः विहितानां लोकप्रिय परिष्काराणां चर्चा कृता। प्रधानमन्त्री प्रावोचत् यत् अस्मदीय परिष्काराणां मूलमन्त्रोऽस्ति नागरिकेषु विश्वासः। यदि भवतां पार्श्वे शताब्दस्यास्य पञ्चमवर्षात् पूर्वं प्रकाशितानि पञ्चशतस्य एकसहस्रस्य च रूप्यकाणां मुद्रापत्राणि सन्ति तर्हि तानि अचिरमेव निकटस्थ बैंकशाखायां गत्वा नूतनैः मुद्रापत्रैः परिवर्तयन्तु। यतोहि अस्य मासस्य त्रिंशत् दिवसानन्तरं तानि धनपत्राणि वैधानि तु भविष्यन्ति परञ्च तेषां परिचालनम् अवरुद्धं भविता। साम्प्रतं च तावत् काश्चन द्रुतवार्ताः। मुम्बय्यां विषाक्त मद्य प्रकरणस्य मुख्यारोपी मंसूर इति प्रसिद्धनामा अतीकः दिल्ल्यां निगृहीतः। इदानीं यावत् विषाक्त मद्यपानात् मृतानां संख्या एधित्वा 2 अधिक 100 संवृत्तास्ति। तत्रान्तरे महाराष्ट्र शासनेन प्रकरणमेनत् अन्वीक्षितुं मुख्य सचिवस्य आध्यक्ष्ये समितिरेका संघटितास्ति या हि प्रकरणं सूक्ष्मेक्षिकया अन्वीक्ष्य मासत्रयाभ्यन्तरे विवरण जातं प्रस्तोष्यति। CBSE इति केन्द्रीय माध्यमिक शिक्षा परिषद सर्वोच्च न्यायालयस्य आदेशानुसारी जुलाई मासस्य 25 दिवसे AIPMT इति अखिल भारतीय प्रागायुर्विज्ञान परीक्षां पुनः आयोजयितुं निर्णीतवती अस्ति। आयादधिक सम्पत्ति सन्धारण प्रकरणे तमिलनाडु मुख्यमन्त्रिणः जे जयललितायाः विमोचनं विरुध्य कर्णाटक शासनेन ह्यः सर्वोच्च न्यायालये याचिकिका प्रस्तुता। याचिकायामस्यां कर्णाटकोच्च न्यायालयस्य आदेशं निरस्तीकर्तुम् अध्यर्थितमस्ति। कर्णाटकोच्च न्यायालयेन मे मासस्य 11 दिवसे जयललितां विमोचयितुम् आदिष्टमासीत्। वित्तमंत्री अरुण जेटली अवादीत यत् यदि भूम्यधिक ग्रहण संशोधन विधेयकं लोकसभायां नाभ्युपगच्छति तर्हि संसदः संयुक्त सत्रं आकारयिष्यते यतोहि विधेयकस्यास्य अभ्युपगमनं भाविचरणीयेभ्यः आर्थिक परिष्कारेभ्यः भारतस्य आर्थिक वृद्धि लक्ष्य प्राप्तये च परमावश्यकमस्ति। दिल्ली शासनस्य भूरि प्रयासानन्तरमपि शासकीय चिकित्सालयानां आवासीय चिकित्सकानां कार्यविरामान्दोलनं नैवावसितम्। अतः प्रशासनस्य अनुशासनात्मक पदक्षेपान्तर्गतं तान् विरुध्य एस्मा इति अधिनियमं प्रवर्तितमस्ति। यद्यपि दिल्ली शासनेन चिकित्सकानां नैकाः अध्यर्थनाः अभिस्वीकृताः परञ्च चिकित्सकाः शासनपक्षतः लिखिताश्वासनम् इच्छन्ति। दक्षिण पश्चिमीया प्रावृत् गुजरात मध्य प्रदेश बिहार राज्यानां कतिपय भागान् छत्तीसगढ़ झारखण्डयोश्च अधिकांश क्षेत्राणि सम्प्राप्तास्ति। ऋतु विभागेन उदीरितं यत् प्रावृषः आरम्भानन्तरं देशस्य प्रतिशतं 78% क्षेत्रेषु सामान्यात् प्रतिशतं 120% वृष्टिः सञ्जातास्ति। दिल्ली विधानसभायाः आयव्ययपत्रकीयं सत्रं ह्यः प्रभृति समारब्धम्। सत्रारम्भे एव भारतीय जनता पार्टीति दलेन तोमर विषयम् अधिकृत्य मुख्यमन्त्रिणः वक्तव्यम् अभियाचितम्। पश्चात् मुख्यमन्त्रिणा अध्यर्थनानुसारि विषयोऽयं स्पष्टीकृतः। दक्षिण सूडाने अनुवर्तमान भीषण युद्ध कारणात् जनाः बुभुक्षया मृत्युमुखं प्रविशन्ति। तत्र विगतेषु कतिपय सप्ताहेषु हिंस्र घटनासु वृद्धिः दरीदृष्टास्ति। दक्षिण कोरिया देशे मर्स इति रोगस्य नूतनानि 3 प्रकरणानि गतवासरे समक्षमागतानि। अनेन एतद् रोग पीडितानां संख्या एधित्वा 75% संवृत्ता अस्ति। रोगेणानेन इदानीं यावत् 27 जनाः मृताः।